अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। ओडिशातटं स्पृष्टवान् दाना इत्याख्यः चक्रवातः। तीव्रवात्या सह अतिवृष्टिः तत्र प्रवर्तमाना। अनेकाः विमानसेवाः रेलयानसेवाः च स्थगितीकृताः। भारत जर्मनी देशयोः मिथः अन्तः प्राशासनिक परामर्शपरम् उपवेशनम् अद्य। प्रधानमन्त्री नरेन्द्र मोदी अथ जर्मनी देशस्य शासनाध्यक्षः शोल्ज इत्यसौ कुर्यातां पारस्परिकसंवादम्। झारखण्डराज्ये प्रथमचरणपरस्य निर्वाचनस्य नामाङ्कनार्थमद्य अन्तिमं दिनम्। वायनाड लोकसभासने अथ 47 विधानसभासनेषु उपनिर्वाचनाय अद्य नामाङ्कनपत्राणां पूरणं सम्भवेत्। महाराष्ट्रनिर्वाचनार्थं नामाङ्कनप्रक्रिया तीव्रीभूता। देवेन्द्र फडणवीस इत्यसौ अद्य कुर्यात् नामाङ्कनम्। महाविकास अघाड़ी अथ महायुति इत्येतयोः दलीयसंयुत्योः साम्प्रतमपि आसनानां विभाजने विचारक्रमः जायमानः। अथ क्रीडावार्तासु पुणे क्रिकेट निकषस्पर्धायाः प्रथमदिवसात् परं भारतं स्वपर्यायम् अग्रे सारयेत्। ह्यः तावत् न्यूजीलैण्ड् दलेन अर्जिताः स्वीये प्रथमपर्याये 49,200 धावनाङ्काः। साम्प्रतं वार्ताः विस्तृतीकृताः। दाना इत्याख्य चक्रवातः ह्यः निशीथे ओडिशा पश्चिमबङ्गालतटे स्पृष्टवान्। ऋतुविज्ञान विभागीय सूचनानुसारेण चक्रवातस्य स्थलक्षेत्रीय प्रवेशसमये शततः 20 किलोमीटर संमिता गतिः आसीत्। अनुमानानुसारं स्थलप्रवेशसमये समुद्रे तरङ्गाः सामान्यापेक्षया 2 मीटर् मितादधिकाः अंकितं गताः। अनुमीयते यत् 21-200 आगतस्य यास् इत्यस्य चक्रवातस्य यादृशः दुष्प्रभावः आसीत् तद्वदेव दाना इत्येतस्य चक्रवातस्य अपि भवेत् इति। इदानीं प्राशासनिककर्मचारिणः अपि दाना चक्रवातम् आलक्ष्य पूर्णसञ्चेतनायां सन्ति। भारतीयतटरक्षकदलस्य अथ राष्ट्रियापत्प्रतिकारबलस्य च अनेके समूहाः आपत्कालमेतं न्यूनायितुं सर्वतः सन्नद्धाः। भुवनेश्वरनगरस्य बीजूपट्टनायकान्ताराष्ट्रियविमानपत्तने ह्यस्तनसायङ्कालादेव 16 होराः यावत् विमानसञ्चालनं सम्पूर्णतः स्थगितमस्ति। दाना इत्येतेन चक्रवातेन रेलयानसेवाः विशेषतः स्थानीय रेलसञ्चालनसेवाः अपि पिहिताः सन्ति। दिल्लीस्थर्तु विज्ञान विभागस्य निदेशकेन मृत्युञ्जय महापात्रेण ओडिशा पश्चिमबङ्गालराज्ययोः दाना चक्रवातम् अभिलक्ष्य दिनद्वयार्थम् अतिवृष्टेः सञ्चेतना तावत् प्रकटिता अस्ति। ओडिशा पश्चिमबङ्गालराज्ययोः तटवर्तिषु क्षेत्रेषु आगतं दाना इत्येतं भीषणचक्रवातम् आलक्ष्य रेलमन्त्रालयेन उच्चस्तरीयम् उपवेशनं समाचरितम्। एतस्मिन् उपवेशने सम्बद्धानां क्षेत्रीयसेवानां सज्जताः समीक्षितुं गताः। उच्चस्तरीयस्य एतस्य उपवेशनस्य अध्यक्षतां केन्द्रीयरेलमन्त्री अश्विनी वैष्णवः कृतवान्। एतस्मिन् अवसरे रेलवे बोर्ड इत्येतस्य अध्यक्षः कार्यपालकाधिकारी सर्वे सदस्याः पूर्ववर्ती तट दक्षिणपूर्व रेलसेवयोः महाप्रबन्धकौ खड़गपुर चक्रधरपुर आर्द्रा खुर्दा रोड इत्येतेषां च मण्डलप्रबन्धकाः सहभागं कृतवन्तः। रेलमन्त्री न्यूनतम व्यवधानेन सह अधिकाधिकाः सज्जताः सुनिश्चेतुं निर्दिष्टवान्। असौ एतदपि उक्तवान् यत् यात्रिभ्यः न्यूनातिन्यूना असुविधा यथा न भवेत् तथा कार्यादिकं समाचरणीयम्। जर्मनी देशस्य शासनाध्यक्षः ओलाफ शोल्ज इत्यसौ सप्तमक्रमिकाय IGC इति अन्तः प्राशासनिक परामर्शकार्यक्रमाय त्रिदिवसीयां यात्रां करोति। असौ भारतं प्राप्नोत्। विगतरात्रौ नवदिल्लीस्थिते विमानस्थले तदीयं भव्यं स्वागतं जातम्। असौ अद्य प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलेत्। अनन्तरं च उभौ अपि नेतारौ ताज पैलेस इत्यत्र ऐषमः जर्मन बिजनेस इति व्यापाराधृतम् 18 एशिया प्रशान्त सम्मेलनम् उद्घाटयेताम्। ततः च हैदराबाद हाउस इत्यत्र अन्तः प्राशासनिक परामर्श विषयकः संवादः स्यात्। अथ देशयोः मिथः अनेकेषां सहमतिपत्राणां परस्परं
विनिमयः अपि भवेत्। अवधेयास्पदम् एतत् यत् इतः पूर्वं चान्सलर् पदासीनः ओलाफ् शोल्ज़् इत्यसौ गतवर्षे द्विवारं भारतयात्राम् अकरोत्। असमराज्यस्य मुख्यमंत्री हिमंत बिस्वा शर्मा इत्यसौ कांग्रेसदले वंचितवर्गीयाणां स्थानं किं विधम् इति सर्वजनसमक्षमागतम् इति साक्षेपमुक्तवान्। असौ उक्तवान् यत् मल्लिकार्जुन खड़गे इत्येतेन सम्बद्धस्य दृश्याङ्कनस्य समक्षमागते सति सम्प्रति कांग्रेसदले वंचितवर्गीयाणां वास्तविकी स्थितिः का इति तस्मिन् विषये जनेभ्यः न किमपि अधिकं सूचनीयम् अवशिष्टमस्ति इति। कांग्रेस का अंदर दलितों का पोजीशन क्या है? बाहर राहुल गांधी दिखाता है कि कांग्रेस पार्टी दलितों को समर्थन करता है, दलितों को समता का भागीदारी देता है, लेकिन अंदर खाना का बात कैसा होता है, दलितों को कैसे अपमान किया जाता है। काल का वीडियो जो बाहर हुआ, खड़गे जी का साथ जो हुआ, उसका बात लोगों को बताने के लिए और कुछ नहीं रह गया है। कांग्रेस का पर्दा साफ हो चुका है। दलितों को वो बाहर में दिखाता है कि हम लोग दलितों का साथ है, अंदर में दलितों को अपमान किया जाता है, एज ए थर्ड क्लास सिटीजन ट्रीट किया जाता है, अनटचेबिलिटी को प्रैक्टिस किया जाते हैं। महाराष्ट्रे महाविकास आघाडी इति तस्याः दलीयसंयुत्याः प्रमुखेषु त्रिषु दलेषु विधानसभा निर्वाचनार्थम् आसनानां संविभाजनं प्रतिदलं 85 संख्यानुगुणं जातमस्ति। महाराष्ट्रे महाविकास आघाडी इति तस्याः दलीयसंयुत्याः अनुसारेण 18 निर्वाचनासनानि सहयोगिदलेभ्यः त्यज्यते। एतस्याः संयुत्याः नेतारः उक्तवन्तः यत् कस्मै दलाय कियत् स्थानं दीयेत इत्यत्र चर्चा जायमाना अस्ति। वस्तुतः 33 आसनेषु संशीतिः अस्ति, यत्र 18 आसनानि लघुसहयोगिदलेभ्यः प्रदत्तानि भवेयुः इति समाकल्यते। भाजपा इत्येतस्य दलस्य प्रवक्ता शहजाद पूनावाला इत्यसौ शिवसेना यूबीटी इत्येतत् दलम् आक्षिप्तवान्। महाराष्ट्र विधानसभा निर्वाचनानुगुणम् उद्धव ठाकरे इत्येतम् आलक्ष्य असौ अवदत् यत् एतस्मिन् क्रमे असौ न तु मुख्यमन्त्रिप्रत्याशित्वं भजते न च तस्मै शताधिकानि आसनानि निर्वाचनार्थं दत्तानि सन्ति। पूर्वं यदा उद्धवः भाजपा इत्येतेन दलेन सह आसीत् तदा तस्य एतादृशी दुर्गतिः न आसीत्। एतदतिरिच्य शहजाद पूनावाला इत्यसौ कांग्रेसदले अपि वाग्बाणैः प्रहृतवान्। जब एक समय पे वो हमारे गठबंधन में रहते थे तो मातोश्री से टिकट डिसाइड होकर जाती थी और कितनी सीटों पे लड़ते थे। आज ना मुख्यमंत्री चेहरा बनने के लिए उनको अनुमति दी गई है कांग्रेस और एनसीपी शरद पवार फैक्शन के द्वारा, ना उनको 100 सीटों से अधिक सीटें दी गई है, 85 सीट पर सिमट गए हैं। और कांग्रेस पार्टी भी इंडी अलायंस में कच्चा नींबू बनती जा रही है। कच्चा नींबू वो होता है जिसको पूरा ओवर भी नहीं दिया जाता, मिनी ओवर बॉल करते हैं, इनको खिलाते नहीं है, बाहर 12th मैन रखते हैं। कांग्रेस पार्टी की भी दयनीय स्थिति ये है कि कांग्रेस 100 सीट नहीं लड़ पा रही है महाराष्ट्र में। तो कांग्रेस पार्टी आज जिस प्रकार से एक प्रकार से इररिलेवेंट होती जा रही है हर स्टेट में, और उद्धव जी जिन्होंने इतना बड़ा विचारधारा में बदलाव किया, सावरकर जी को गाली देने वाले लोगों के साथ बैठ गए, हिंदुत्व का अपमान करने वाले लोगों के साथ बैठ गए, वहाँ जाकर मिला क्या अब उद्धव जी खुद ही बताए। मुझे लगता है उनको बड़ा मलाल महसूस होता होगा। दिल्ल्यां वायुप्रदूषणस्तरः अनुदिनं वर्धमानः अस्ति। अनेकेषु क्षेत्रेषु ह्यः AQI इति वायुप्रदूषणसूचकाङ्कः 90+300तः अपि अधिकः अङ्कितं गतः। आनन्दविहार, जहाङ्गीरपुरी, द्वारका इत्येतेषु क्षेत्रेषु वायुप्रदूषणसूचकाङ्कः परस्परं स्पर्धमानः आरक्षितः। एषु दिवसेषु दिल्ल्याः वायुगुणवत्तास्तरः अत्यन्तं निकृष्टश्रेणीं प्राप्नोति, येन श्वाससम्बद्धाः गम्भीररोगाः भवितुमर्हन्ति। अवधेयं यत् सामान्यरूपेण वायुगुणवत्ता 0तः 50 यावदेव प्रशस्ता भवति, परं दिल्ली महानगरस्य अनेकेषु क्षेत्रेषु एषः स्तरः प्रायः 400 यावत् प्राप्तः अस्ति। दिल्ल्यां न केवलं वायुः अपितु नदीजलमपि विषमयं दरीदृश्यते। यमुनानद्याः जलम् अत्यन्तं फेनिलं दृश्यमानमस्ति। अग्रिममासस्य आरम्भे एव सूर्यषष्ठीमहापर्व अस्ति, परं यमुनानद्याः कालिन्दीकुञ्जक्षेत्रं फेनाच्छन्नं। यद्यपि जलविभागेन कालिन्दीकुञ्जघट्टे जलं स्वच्छीकर्तुं प्रयासाः क्रियमाणाः सन्ति, जलपरिष्करणाय योग्यरसायनानां प्रयोगः अपि तत्र विधीयमानः एव। तथापि नद्याः विषमयी फेनिलस्थितिः अधुना अपि न समाप्तिं गता।
दिल्ल्याः जनता आकाशात् भूमिं यावत् प्रदूषणप्रकोपं सम्मुखीकरोति। जनाः सम्यक्तया श्वासं ग्रहीतुमपि न प्रभवन्ति। एतस्मिन् प्रकरणे विगतेभ्यः कतिपयदिनेभ्यः भाजपा इति दलम् आम आदमी पार्टी इति दलम् आक्षिपति। एतस्मिन्नेव क्रमे भाजपा इत्येतस्य दलस्य दिल्लीप्रदेशाध्यक्षः वीरेन्द्र सचदेवाः स्वविरोधप्रदर्शनाय ITO इत्यस्य क्षेत्रस्य यमुनाघट्टं प्राप्तवान्। तत्र च असौ विरोधप्रदर्शनक्रमे प्रदूषिते यमुनाजले अवगाहनमपि विहितवान्। सहैव यमुनानद्याः स्वच्छतायाः विषये संवादार्थम् आम आदमी पार्टी इत्येतस्य दलस्य राष्ट्रीय संयोजकम् अरविंद केजरीवालम् अथ दिल्ली मुख्यमंत्री पदासीनाम् आतिशीम् अपि असौ आमन्त्रितवान्। विगतदिवसेषु शताधिकाः गृहस्तरीयाः अन्ताराष्ट्रियस्तरीयाः च विमानसेवाः विस्फोटपरां तर्जनाम् अवाप्तवत्यः। एतत् सर्वं समालक्ष्य सामाजिकान्तर्जालफलकानि यां शैलीम् अनुसरन् तदभिलक्ष्य केन्द्रप्रशासनेन आक्षेपः कृतः। केन्द्रप्रशासनेन माइक्रो ब्लॉगिंग साइट इत्येतदुद्दिश्य उक्तं यत् एतद्धि अपराधस्य प्रचारसमम् इति। एतदवरोद्धुम् एक्स मेटा इत्यादीनां सामाजिकान्तर्जालफलकानां प्रतिनिधयः समुचितं कार्यं सम्पादयेयुः इति केन्द्रप्रशासनेन आदिष्टमस्ति। वस्तुतः गतेषु 8 दिनेषु शताधिकविमानसेवाः मिथ्याविस्फोटतर्जनां प्राप्तवत्यः। एतस्मात् उड्डयनसेवाः कुप्रभाविताः अपि जाताः। एतेन वस्तुतः यात्रिकाणां सुरक्षाविषये चिन्ता अपि वर्धिता अस्ति। एयर इंडिया, इंडिगो, विस्ताराकाशादि विमानसेवाः एताभिः मिथ्याविस्फोटनतर्जनाभिः अधिकप्रभाविताः जाताः सन्ति। कर्णाटकराज्यस्य आध्यात्मिकराजधान्याम् उडुपी क्षेत्रे 51तमम् अखिल भारतीय प्राच्यविद्यासम्मेलनं ह्यः प्रभृति समारब्धमस्ति। अक्टोबर् मासस्य 24 दिनाङ्कतः 26 दिनाङ्कं यावत् विशिष्टस्य सम्मेलनस्य आयोजनं जायते इति अवधेयम्। गतदिवसे सम्मेलनस्य उद्घाटनसमारोहः प्रातः विशेषतः पर्याय श्रीपुत्तिगे पीठाधीश्वरस्य श्रीगुणेन्द्रतीर्थस्वामिनः योगगुरोः स्वामिरामदेवस्य च सान्निध्ये जातः। अवधातव्यमस्ति यत् भारतीय विद्वत् परिषत्, पर्यायपुत्तिगे मठः, केन्द्रीय संस्कृत विश्वविद्यालयः इत्येतस्य संस्थात्रयस्य प्रमुखाणाम् अन्येषां विदुषां च भव्या समुपस्थितिः अपि तत्र दृष्टिं गता। चतुर्वेदघोषः, विद्वत्सम्माननं, ग्रन्थानां लोकार्पणं, महामहोपाध्यायोपाधिप्रदानम् इत्यादयः विशिष्टाः कार्यक्रमाः उद्घाटनस्य अङ्गभूताः आसन्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।